अर्कवर्चारिन्द्रग्रावाणो अनिरिस्तदोषाः अनश्वासोये पवयोर्था इन्द्रेशिराभ्यवर्तन्तरस्योरो यद इन्द्रभयावहे तदोरो अभयं कृधि मखवच्छन्दितवदन्न ऊतये विद्विषा विवृषोदहि स्वस्तिरा विषस्पतिर्वृत्रः विवृषोमसि वृषेन्द्रः पुर एतरस्वस्तिरा अभयङ्करः महागुम्मिन्द्रो वज्रवाहः षोडशी शर्म यच्छतो स्वस्तिरा मघवाकरो निहन्तु पाप्मानं योऽस्मान् द्वेष्टि सदोषा इन्द्रसगनो परद्भिः सोमं विपवृत्रहञ्छूरविद्वान् निहिषद्रूपुरपवृथोनुढस्माधाभयवो विश्वदानः अग्निरारिष्मान् समनस्पतिभिरारिष्मान् तेनत्वारिषारिष्मन्दं करोमि सोमारिष्मान् स ओषधीभिरारिष्मान् तेनत्वारिषारिष्मन्दं करोमि यज्ञारिष्मान् स्वरक्षिणाभिरारिष्मान् तेनत्वारिषारिष्मन्दं करोमि